कल्याण जगन्नाथ हरि बोलो हरि हरि बोलो हरि हरि बोलो हरि बोलो हरि हरि बोलो हरि हरि बोलो इंद्रस्य तुवा भागग्गुं सोमेन तानकमे विष्णो हरियग्गोरक्षसुवा अग्ने व्रतपते व्रतं चारिष्यामि तच्छावेयं तन्मे राजताम् इदामहमन्रोधात् सत्यवमये कस्त्वायो जगते सत्वायो जगते तस्मै त्वायो जगते कर्माणि मां वेसाय वाम् प्रातिष्ठद्वारकियो प्रातिष्ठा अरातायो निम् आस्मिन्ने तं द्वा समिद्भिरङ्गिरो देवा भुवोम्ना भूयेदेव हरि बोलो हरि हरि बोलो हरि हरि नमस्ते पृथिवीदेव यजने पृष्ठे मन्नादाय हरि विराज देवात्मातङ्गाय धीयते देवस्तोराह्योभिः अग्निर्ज्योतिर्सन्त्वावायुमतीं प्राणवतीं सर्गायोपदधामिमास्वतीम् अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा हरिः ओम् स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्यो अरिष्टनेमिः स्वस्ति नो